अथाष्टादशः सर्गः। तथा विप्रेक्षमाणस्य वनम् पुष्पितपादपम् विचिन्वतश्च वैदेहीम् किञ्चिच्छेषानिशाभवत्। षडङ्गवेदविदुषाम् क्रतुप्रवरयाजिनाम् शुश्राव ब्रह्मघोषान् स विरात्रे ब्रह्मरक्षसाम्। अथ मङ्गलवादित्रैः शब्दैः श्रोत्रमनोहरैः प्राबोध्यत महाबाहुर्दशग्रीवो महाबलः। विबुध्यतु महाभागो राक्षसेन्द्रः प्रतापवान्। स्रस्तमाल्याम्बरधरो वैदेहीमन्वचिन्तयत्। वृषम् नियुक्तस्तस्याम् च मदनेन मदोत्कटः। न तु तम् राक्षसः कामम् शशाकात्मनिगूहितुम्। स सर्वाभरणैर्युक्तो बिभ्रच्छ्रियमनुत्तमा ताम् नगैर्विविधैर्जुष्टाम् सर्वपुष्पफलोपगैः वृताम् पुष्करिणीभिश्च नानापुष्पोपशोभिताम् सदा मत्तैश्च विहगैर्विचित्राम् परमाद्भुतैः ईहामृगैश्च विविधैर्वृताम् दृष्टिमनोहरैः वीथीः सम्प्रेक्षमाणश्च मणिकाञ्चनतोरणाम् नानामृगगणाकीर्णाम् फलैः प्रपतितैर्वृताम् अशोकवनिकामेव प्राविशत्सन्ततद्रुमाम् अङ्गनाः शतमात्रम् तु तम् व्रजन्तमनुव्रजन् महेन्द्रमिव पौलस्त्यम् देवगन्धर्वयोषितः दीपिकाः काञ्चनीः काश्चिज्जगृहुस्तत्र योषितः बालव्यजनहस्ताश्च तालवृन्तानि चापराः काञ्चनैश्चैव भृङ्गारैर्जह्रुः सलिलमग्रतः मण्डलाग्रावृषीश्चैव गृह्यान्याः पृष्ठतो ययुः काचिद्रत्नमयीम् पात्रीम् पूर्णाम् पानस्य भ्राजतीम् दक्षिणा दक्षिणेनैव तदा जग्राहपाणिना राजहंसप्रतीकाशम् छत्रम् पूर्णशशिप्रभम् सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययौ निद्रामदपरीताक्ष्यो रावणस्योत्तमस्त्रियः अनुजग्वः पतिम् वीरम् घनम् विद्युल्लता इव या विद्धहारकेयूराः समामृदितवर्णकाः समागलितकेशान्ताः सस्वेदवदनास्तथा घूर्णन्त्यो मदशेषेण निद्रया च शुभाननाः स्वेदक्लिष्टाङ्गकुसुमाः समाल्याकुलमूर्धजाः प्रयान्तम् नैरृतपतिम् नार्यो मदिरलोचनाः बहुमानाच्च कामाच्च प्रियभार्यास्तमन्वयुः स च कामपराधीनः पतिस्तासाम् महाबलः सीतासक्तमनामन्दो मन्दाञ्चितगतिर्बभौ ततः काञ्चीनिनादम् च नूपुराणाम् च निस्वनम् शुश्राव परमस्त्रीणाम् कपिर्मारुतनन्दनः तम् चाप्रतिमकर्माणमचिन्त्य बलपौरुषम् द्वारदेशमनुप्राप्तम् ददर्श हनुमान् कपिः दीपिकाभिरनेकाभिः समन्तादवभासितम् गन्धतैलावसिक्ताभिर्ध्रियमाणाभिरग्रतः कामदर्पमदैर्युक्तम् जिह्मताम् रायते क्षणम् समक्षमिव कन्दर्पमवविद्धशरासनम् मथितामृतफेनाभमरजो वस्त्रमुत्तमम् स पुष्पमवकर्षन्तम् विमुक्तम् सक्तमङ्गदे तम् पत्रविटपेलीनः पत्रपुष्पशतावृतः समीपमुपसङ्क्रान्तम् विज्ञातुमुपचक्रमे अवेक्षमाणस्तु तदा ददर्श कपिकुञ्जरः रूपयौवनसम्पन्ना रावणस्य वरस्त्रियः ताभिः परिवृतो राजा सुरूपाभिर्महायशाः तन्मृगद्विजसङ्घुष्टम् प्रविष्टस्प्रमदावनम् क्षीबो विचित्राभरणः शङ्कुकर्णो महाबलः तेन विश्रवसः पुत्रः सदृष्टो राक्षसाधिपः वृतः परमनारीभिस्ताराभिरिव चन्द्रमाः तम् ददर्श महातेजास्तेजोवन्तम् महाकपिः रावणोऽयम् महाबाहुरिति सञ्चिन्त्य वानरः सोऽयमेव पुराशेते पुरमध्ये गृहोत्तमे
अवप्लुतो महातेजा हनूमान् मारुतात्मजः स तथाप्युग्रतेजाः स निर्धूतस्तस्य तेजसा पत्रे गुह्यान्तरे सक्तो मतिमान् संवृतोऽभवत् स तामसितकेशान्ताम् शुश्रोणीम् संहतस्तनीम् दिदृक्षरसितापाङ्गीमुपावर्तत रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 18 सर्गः।